जावान् वशवान् भवति य एवं वेद यो पामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद यो पामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद यो पामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति य एवं वेद यो पामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद यो पामायतनं वेद आय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ श्री वेङ्कटेशाय विद्महे श्रीमन्नाथाय धीमहि तन्नो श्रीश प्रचोदयात् ॐ गोपालाय विद्महे गोपीजनवल्लभाय धीमहि तन्नो गोपाल प्रचोदयात् ॐ श्री वेङ्कटेशाय विद्महे श्रीमन्नाथाय धीमहि तन्नो श्रीश प्रचोदयात् ॐ श्री सत्यनारायण स्वामिने नमो नमः तिरुमल तिरुपति श्री वेंकटेश्वर स्वामिने नमो नमः इति श्री सुवर्ण दिव्य मंत्र पुष्पाणि समर्पयामि చేతులను పుష్పాలు స్వామికి సమర్పించండి. दक्षिणतां मूलं समर्पयामि।